ब्रह्मणे नमः विठ्ठलसुभदामोदर पुष्केशवमानमदेवपुनरिकाक्षिणे नमः नमस्तुत्यपरा ब्रह्मणे नमः रामाय रामचन्द्राय वर्गं नरदि भीमसर्वरुद्रभूपदे आगिरास्यं सोमरास्यं अपनोगिनीस्यं कृतोकृतोकुञ्चरं लग्नञ्च आदगट्टञ्च पुस्तवेवरं तलवालि ब्रह्मगोडि वैद्यवैद्योर्यं देवताभ्यान्दव सर्वाभ्यान्दव गुरुर्ब्रह्मन् गुरुर्विष्णु गुरुदेवो महेश्वर साक्षात् परब्रह्मणे नमः नमस्तुतिगणाधिगणपतये नमः तदेव लग्नं धारावनं चन्द्रावनं विष्णु विघ्नेश्वर परब्रह्मणे नमः नानपेरेपु तोटवारि नमस्तुति परब्रह्मणे नमः पेटय नामदेस्य अमपेरु राघव नामदेस्य ఈ వంశం మీ కుటుంబ సభ్యుల పేరు తర్వాత అమ్మనైన తర్వాత మీరు రాములు ధర్మపత్రి శ్యామల నామదేశ్య సంతానం పిల్లలు